श्रीमन्नारायण्यम् दशकम् नैन्टि एय्ट् यस्मिन् यत इदमभवत् येन चेदम् य एतद् योऽस्मादुक्तीर्णरूपः खलु सकलमिदम् भासितम्न्यस्य भासा यो वाचाम् दूरदूरे पुनरविमनसाम् यस्य नो किमु पुनरपरे कृष्ण तस्मै नमस्ते रप्पाहने जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकौ वा न यस्मिन् लोकानाम् मूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छः क्षीररूपो पिचबहुतररूपो बभात्यद्भुतात्मा तस्मैकैवल्यधाम्ने परं सपरिपूर्णाय विष्णो नमस्ते नोति नियञ्चम् न मत्यम् न च सुरमसुरम् न स्त्रियम् नो पुमांसम् न द्रव्यम् कर्मजातिम् गुणमपि सद् सद्वापि ते पूर्वमाहो शिष्टम् यस्यानिषेधे सति निगमशतेर्लक्षणा उत्तितः सत् उच्छ्रेणा विद्यमानम् परम् सुखमयम् भाति तस्मै नमस्ते गुरुवायप् शरणरे नमः मायाम् बिन्वितस्त्वम् त्रुदसिमहदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगल् स्वप्नसङ्कल्पकल्पम् संहृत्य सर्वम् तमठ इव पदान्यात्मना कामशक्त्या गम्भीरे तम जायमाने तमसि भितिमिलो भासि तस्मै नमस्ते गुरुवारवा शरणभये नमः शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् कालकृत्या लभन्ति त्वामेकम् विश्वहेतुम् सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तुगीतम् पुरुषपरचिदात्माभिदम् तत्तु तत्त्वम् प्रेक्षामात्रेण मूलम् प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते नमः सत्त्वेनासक्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते यासावविद्या गुणफणिमतिवर् विश्वदृश्यावभासम् विद्या त्वम् सैव याता श्रुतिवचनलवैर्यकृपास्यन्दलाभे संसार्यसभ्यस्फुटनपरशुतामेति तस्मै नमस्ते गुरुवायप्पाशरणभरे नमः भूषासु स्वर्णवद्वा जगति खटशरावादिके वृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुना यद्वितीयम् वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते गुरुवायवा शरणम् हरे नमः यद्भीत्योपेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजात्या पुनरुचितबलीनाहरन्तेनुकालम् येनैवालोकिताः प्राण् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वम् नियन्त्रे वयमपि भवते कृष्णकुर्मः प्रणामम् गुर्वायवा शरणहरे नमः त्रैलोक्यम् भावयन्तम् त्रिगुणमयमिदम् त्यक्षरस्येकवाच्यम् त्रीशानामैक्यरूपम् त्रिभिरपि निगमै दीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तम् त्रियुगनियुषम् त्रिक्रमाक्रान्तविश्वम् त्रैकाल्ये भेदहीनम् त्रिभिरहमनिषम् योगभेदे त्वाम् कुर्वायित्वा शङ्करे नमः सत्यम् शुद्धम् विबुद्धम् जयति तव विपुर्नित्यमुक्तम् निरीनम् निर्द्वन्द्वम् निर्विकारम् निखिलगुणगुणव्यञ्जनाधारभूतम् निर्मूलम् निर्मलम् तन्निरवधिमहिमोल्लासि निर्लीनमन्तर् निस्सङ्गानाम्नीनाम् निरुपमपरमान्नसन्द्रप्रकाशम् कुर्वारप्पाशरे नमः दुर्वारम् द्वादशारम् त्रिशतपरिमलम् षष्टिपर्वाभिवीतम् सम्भ्राम्य क्रूरवेगम् क्षणमनुग जगताच्छिद्य सन्धावमानम् चक्रम् ते कालरूपम् व्यथयतु न तु माम् त्वत्पदयतावलम्बम् विष्णो कार्यसिन्धो पवनपुरपते पापि पाशं हरे नमः यत्तुत्रैलोक्यरूपम् दधदपि च ततो निर्गतानन्दशुद्धज्ञानात्मा वर्तसे त्वम् तव खलु महिमा सोऽपि तावान् किमन्यत तोकस्य भागये वाखिलभुवनतया दृश्यते त्रेषकल्पम् भूयिष्ठम् सान्द्रमोदात्मकमुपरिततो भाति तस्मै नमस्ते हरे नमः अव्यक्तम् ते स्वरूपम् दुरधिकमतमम् तत्तु शुद्धैकसत्त्वम् व्यक्तम् चाप्यैतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टाम् तदिह गुणरसेनैव चित्तम् हरन्ति मूर्तिम् ते संश्रयेऽहम् पवनपुरपते पाहि माम् उष्णरोगा गुरुवारप् शङ्खरे नमः श्रीहरये नमः